ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेम सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला नवुर्वी भवतोकाय तनयाय शम्योः विश्वानिनो दुर्गः जातवेदा सिन्धुं ननाव दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोज्यविता तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदत्सात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सनाश्च होता नव्यश्च सत्सि त्वां चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगामायाजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसंनरेम नाकस्य पृष्ठमभिसंवासानो वैष्णवीं लोक इह मादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।